शतायुधाय शतवीर्याय शतोतये भीमादिशाहे ये चत्वारः पथयो देवयाना अन्तराद्या वा पृथिवी वियन्ति तेषां यो अज्यानिमरीतिमावहात् तस्मै नो देवाः परिदत्तेह सर्वे। ग्रीष्मो हेमन्त उत न वसन्तः शरद्वर्षासु वितन्न अस्तु तेषां ऋतूनां शतशारदानान्निवात एषामभये स्याम। इदुवत्सराय परिवत्सराय संवत्सराय कृणुत बृहन्नमः। तेषां वयगुं समतौ यज्ञियानां ज्योगजिता।